यदा गानसमुद्रं संस्कृतसमुद्रं च मिलतः तदा किं भविष्यति इति चिन्तितवन्तः वा? तस्य फलं तु विलक्षणं भवति। कृतीनां विलक्षणत्वस्य अवगमे अवबोधे च जन्मैकं न पर्याप्तम्। नमस्काराः सर्वेभ्यः। तेषु अद्य अन्यतमं विषयं द्रक्ष्यामः यत् 270 मेळकर्तृरागाणां कटपयादिसङ्ख्यानां च सम्बन्धः। मेळकर्तृरागस्य प्रथमद्व्यक्षरयोः ज्ञानेन तस्य कटपयादिसङ्ख्या, अतः तस्य स्वराणां स्वरस्थानं च अधिगमिष्यामः। एतत् कथम् इति द्रक्ष्यामः वा? प्रथमं कटपयादिसङ्ख्याविषये विचारयामः। व्यवस्थायाः मूलं कुत्र इति न निश्चयेन ज्ञायते। व्यवस्थायाम् अस्यां संस्कृताक्षरसङ्ख्ययोः च सम्बन्धः वर्तते। सरल अवगमनार्थम् इदानीम् एतत् पश्यथ। अत्र पञ्चव्यञ्जनवर्गान् पश्यन्तु। क इत्यक्षरस्य 1 इति संख्या, ख इत्यस्य 2, ग इत्यस्य 3, तथैव क्रमेण चलति। झ इत्यस्य 9 पूरयित्वा ञ इत्यस्य 0 संख्या भवति। एवमेव अग्रिमेषु वर्गीयव्यञ्जनेषु अन्तस्थेषु य इति अक्षरात् प्रथमसङ्ख्या आरभ्यते, तदेव अग्रिमे ऊष्माणेषु गत्वा ह इत्यस्य 8मसङ्ख्या सम्बोध्यते। अतः इदानीं सर्वाणि व्यञ्जनाक्षराणि एकां सङ्ख्यां वहन्ति खलु? अपि च व्यञ्जने मिलितं स्वरं तस्य सङ्ख्यां न व्यत्ययति। उदाहरणार्थं म मा मि मि मु मु मः पर्यन्तं 5 एव सङ्ख्या। संयुक्ताक्षरेषु पूर्णाक्षरस्य सङ्ख्या एव गृह्यते। उदाहरणार्थं क्ष इति अक्षरस्य 6, ञ इत्यस्य 0, त्य इत्यस्य 1। अग्रे यदि वयं पश्यामः, क ट प य अक्षराणां सङ्ख्या 1। अत एव अस्याः व्यवस्थायाः नाम कटपयादि इति। शङ्करवर्मणः सद्रत्नमालायाम् एषा व्यवस्था सूत्ररूपेण श्लोके अस्मिन् प्रदीयते। नञ्ञावचश्च शून्यानि सङ्ख्याः कटपयादयः मिश्रे तूपान्तहल्सङ्ख्या न च चिन्त्यो हलस्वरः। इदानीं मेळकर्तृरागान् द्रक्ष्यामः। शास्त्रीयकर्णाटकसङ्गीते 270 आधारभूतरागाः स्तम्भाः इव दरीदृश्यन्ते, यतः रागप्रासादाः उद्भवन्ति। जनकरागाः इति अन्वर्थनाम तेषाम्। एतेभ्यः एकैकेभ्यः विशिष्टाः सङ्ख्याः दास्यन्ते। रागे विद्यमानानां स्वराणां रागस्य सङ्ख्यायाश्च सम्बन्धः वर्तते। दृश्यमाणाः अङ्काः अग्रे अधिगमनार्थं सहायं करिष्यन्ति। अद्यत्वे मेळकर्तृरागाणां 4 नियमाः अङ्गीकृताः। प्रथमः नियमः, आरोहण अवरोहणयोः 7 अपि स्वराः भवितव्याः। स स्वरात् नी पर्यन्तं स्वरक्रमे एव स्वरैः भवितव्यम् इति द्वितीयः नियमः। आरोहणे पूर्वस्वरात् उत्तरस्वरस्य स्थानम् उच्चैः भवितव्यम् इति तृतीयं नियमम्। स्वरान् अतिक्रमितुम् अथवा अपकर्षयितुं न प्रभवामः। आरोहणम् अवरोहणस्य प्रतिबिम्बं भवितव्यम् इति चतुर्थः नियमः। गोविन्दाचार्यैः एते नियमाः स्थिरीकृताः। रामामात्येन 16शताब्दे एषा मेळाव्यवस्था प्रथमतया प्रस्तुतः। अतः सः अस्याः व्यवस्थायाः जनकरूपेण सम्मानितः वर्तते।
विद्वान् वेङ्कटमखिन् एतान् रागान् क्रमेण सङ्कलयितुम् आरब्धवान्। तदनन्तरं गोविन्दाचार्यैः एषा व्यवस्था स्थिरीकृता। विदुषा वेङ्कटमखिना गोविन्दाचार्येण च 270 एव रागाः निर्दिष्टाः। परं वेङ्कटमखेः व्यवस्थायां केषुचित् रागेषु स्वराः अतिक्रमिताः अथवा पुनरावर्तिताः विद्यन्ते। उदाहरणं द्रक्ष्यामः। वेङ्कटमखेः व्यवस्थायां प्रथमो रागः कनकाम्बरी, यत्र आरोहणे 2 स्वरौ न स्तः। स रे म प द सा सा नि द प म ग रे सा इति कनकाम्बरी। परं गोविन्दाचार्यस्य व्यवस्थायां प्रथमो रागः कनकाङ्गी, यः उपरि निर्दिष्टान् चतुरोऽपि नियमान् पूर्णतया पालयति। द्वे अपि व्यवस्थे रागकटपयादिव्यवस्थाम् अङ्गीकुर्वन्ति। परं गोविन्दाचार्यस्य व्यवस्थावैशिष्ट्यम् एतद्वर्तते यत् स्वरस्थानानि अपि ज्ञातुं शक्नुमः। वेङ्कटमखिव्यवस्थायां स्वरस्थानम् अनुमातुं न शक्यते। इदानीं कटपयादिव्यवस्था, मेलकर्तृरागव्यवस्था च सुस्पष्टे ज्ञाते। मनसि एतन्निधाय इदानीं रागनाम दत्ते, तस्य संख्या, स्वरस्थानानि च कथं प्राप्यन्ते इति द्रक्ष्यामः वा? सुन्दरतया निर्मिता एषा व्यवस्था पामरैरपि अधिगन्तुं सुलभा। उदाहरणेन विवृणोमि। तोडीरागं स्वीकुर्मः। तस्य पूर्णं नाम हनुमत्तोडी इति। अस्य प्रथमौ 2 अक्षरे कटपयादिसङ्ख्यां ज्ञापयन्ति। हकारस्य संख्या 8, नकारस्य संख्या 0। कटपयादिव्यवस्थायां येन क्रमेण संख्याः आगमिष्यन्ति तं परिवर्त्य स्वीकर्तव्यम्। अतः 8 0 परिवर्त्य 0 8 भविष्यति। अतः हनुमत्तोडी अष्टमो रागः। क्रमः एषः विद्यते। रागनाम्नः प्रथमौ 2 अक्षरौ स्वीकर्तव्यौ, तयोः कटपयादिसङ्ख्ये अन्वेष्टव्ये, ते सङ्ख्ये परिवर्त्य रागस्य सङ्ख्या लभ्यते। स्वराणां स्थानं कथं प्राप्स्यते इति द्रक्ष्यामः। रागस्य मेलकर्तृसङ्ख्यायाः एका न्यूना स्वीकृत्य 6 विभक्तव्यम्। विभजनेन आप्तः शेषः च लभ्यते। आप्तसङ्ख्यया रि ग स्वरयोः स्वरस्थानं प्राप्तुं शक्यते। शेषसङ्ख्यया द नि स्वरयोः स्वरस्थानं प्राप्नुमः। एतदेव फलके अत्र दर्शितम्। म स्वरस्य 2 स्थाने एव स्तः। प्रथमषट्त्रिंशत् रागाणां प्रथमं मा स्थानं, 37 आरभ्य द्वितीयं मा स्थानम्। एवं सर्वे स्वरस्थानाः रागस्य संख्यया एव परिगणितुं शक्याः। सर्वेभ्यः धन्यवादाः। नमो नमः।